श्रीगणेशाय नमः। हरि ओम। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् ऊतामृतत्वस्येषा नो यदन्नेनातिरोहति एतावानस्य महिमा तोज्जायांश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयित्पुरुषः पादोऽस्येह भवत्पुनः ततो विश्वं व्यक्रामत्शासनान् शने अभि तस्माद्विराजोऽजायत विराजोऽधिपुरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्म शरद्धवि तं यज्ञं बर्हिषि प्रोक्ष्यन् पुरुषं जातमग्रतः तेन देवा अयजन्तः साध्या ऋषयश्च तस्माद्यज्ञः सर्वहुतः सम्भृतं पृषदाज्यं पशून्तांश्चक्रे वायव्यानारण्यान् ग्राम्याश्च तस्माद्यज्ञः सर्वहुतरुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा जायन्त एकेचोभयदतः गावो हजज्ञिरे तस्माज्जाता अजावयाः यत्पुरुषं व्यदधुक्ततिधा व्यकल्पयन् मुखं किमस्य कौ बाहुः काऊरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यपद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकान् अकल्पयन् सप्तास्यासन् परिधय त्रिसप्तः समीरः कृताः देवा यद्यन्तन्वाना अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु न स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जीगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः।